यक्षप्रश्नः गद्यकथा अनुवर्तनं चतुर्थं वर्णक्रमः कृष्णवर्णेन कथाश्रावणं रक्तवर्णेन वैशम्पायनजनमेजयसम्बद्धं नीलवर्णेन सम्भाषणं हरितवर्णेन लेखिकावचनम्। इदानीं पर्यन्तं युधिष्ठिरं विहाय अन्ये पाण्डवाः आज्ञां तिरस्कृतवन्तः, भूमौ पतिताः च। अग्रे यक्षः वदति, अहं बकः, अहम् एव तव अनुजान् यमलोकं प्रेषितवान्, त्वं पञ्चमः भवसि किम्? हे तात, जलं मा पिब, एतद् मम जलम् अस्ति। अहं प्रश्नान् पृच्छामि, उत्तराणि वद, अनन्तरं यावत् इच्छसि तावत् जलं पिब, नय च इति। युधिष्ठिरः वदति, भवान् कः? एतत् कार्यं शकुनिना न कृतं। भवान् 11 रुद्रेषु प्रथमः वा? 33 वसुषु प्रथमः वा? 1,100 मरुत्सु प्रथमः वा? मम अनुजाः हिमवान्, परियात्रः, विन्ध्यः, मलयः च इति 4 पर्वताः इव। हे बलवतां वर, महाकार्यं कृतं त्वया। देवाः वा, गन्धर्वाः वा, असुराः वा, राक्षसाः वा न शक्तवन्तः। तव कार्यं किम्? तव उद्देशः कः इति अहं न जानामि, ज्ञातुम् इच्छामि। कुतूहलम् अधिकम् अस्ति, भीतिः अपि अस्ति। मम हृदयं कम्पते, मम शिरः तपति। हे भगवन्, भवान् कः इति युधिष्ठिरः वदति। यक्षः वदति, अहं यक्षः अस्मि, बकः नास्मि। मम कारणेन एव तव अनुजाः मृताः, तव भद्रं भवतु इति। वैशम्पायनः अग्रे वदति, हे राजन्, एतत् श्रुत्वा युधिष्ठिरः यक्षस्य समीपं गच्छति। यक्षः स्वं रूपं स्वीकरोति। सः तलसवृक्षः इव उन्नतः, पर्वतः इव महाकायः, सूर्यस्य इव प्रकाशः तस्य, मेघस्य गर्जनम् इव ध्वनिः च। यक्षः वदति, हे राजन्, तव अनुजाः मम आज्ञां तिरस्कृतवन्तः, बलात् जलं पीतवन्तः, अतः एव मृताः। हे राजन्, जलं मा पिब, एतत् मम जलम् अस्ति। अहं प्रश्नान् पृच्छामि, उत्तराणि वद। हे कौन्तेय, अनन्तरं जलं पिब, नय च इति। युधिष्ठिरः वदति, हे यक्ष, यत् मम नास्ति तद् अहं न इच्छामि। सज्जनाः तथैव कुर्वन्ति। हे प्रभो, त्वं पृच्छ, यथा ज्ञानम् अहम् उत्तराणि वदामि इति। यक्षः वदति, किं सूर्यम् उपरि नयति? तस्य मित्राणि के? कः तम् अधः आनयति? सूर्यस्य आधारः कः इति। युधिष्ठिरः वदति, ब्रह्मा सूर्यम् उपरि नयति, देवाः तस्य मित्राणि, धर्मः तम् अधः आनयति, सत्यम् एव सूर्यस्य आधारः इति। यक्षः वदति, मनुष्यः केन कारणेन श्रोत्रियः भवति? उन्नतस्थानं कथं प्राप्नोति? कथम् अन्ये तम् अनुचरन्ति? हे राजन्, कथं बुद्धिमान् भवति इति।
युधिष्ठिरः वदति, श्रुतीनाम् अध्ययनेन मनुष्यः श्रोत्रियः भवति। तपसः कारणेन उन्नतस्थानं प्राप्नोति। मनः दृढम् अस्ति चेत् अन्ये तम् अनुचरन्ति। वृद्धानां सेवया बुद्धिमान् भवति इति। यक्षः वदति, ब्राह्मणानां देवत्वं किं भवति? तेषां कः धर्मः सज्जनानां धर्मः इव भवति? तेषां कः भावः मानवानां भावः इव भवति? तेषां कः भावः दुर्जनानाम् इव भवति इति। युधिष्ठिरः वदति, ब्राह्मणानां देवत्वं तेषां स्वाध्यायः अस्ति। तेषां तपः सज्जनानां धर्मः इव भवति। मरणं तेषां मनुष्यभावं दर्शयति। अन्येषां विषये दुर्वचनं दुर्जनानां भावः इव भवति इति। यक्षः वदति, क्षत्रियाणां देवत्वं किं भवति? तेषां कः धर्मः सज्जनानां धर्मः इव भवति? तेषां कः भावः मानवानाम् इव भवति? तेषां कः भावः दुर्जनानाम् इव भवति इति। युधिष्ठिरः वदति, क्षत्रियाणां देवत्वं तेषाम् अस्त्राणि शस्त्राणि च एव। यज्ञः सज्जनानां धर्मः इव भवति। भयं तेषां मनुष्यभावं दर्शयति। युद्धसमये रणाङ्गणात् पलायनं परित्यागः दुर्जनानां भावः इव भवति इति। एवं यक्षः अनेकान् प्रश्नान् पृच्छति। युधिष्ठिरः यथामति उत्तराणि वदति। सर्वाणि अपि समीचीनानि उत्तराणि एव। यक्षः वदति, भूमेः अपेक्षया किं गुरुः? आकाशस्य अपेक्षया किम् उन्नतं? वायोः अपेक्षया किं शीघ्रं गच्छति? तृणानाम् अपेक्षया किम् अधिकम् इति। युधिष्ठिरः वदति, भूमेः अपेक्षया माता गुरुतरा। आकाशस्य अपेक्षया पिता उन्नतः। वायोः अपेक्षया मनः शीघ्रं गच्छति। तृणानाम् अपेक्षया चिन्ताः अधिकाः इति। यक्षः वदति, किं निद्रायाम् अपि नेत्रं न निमिषति? किं जन्मनः अनन्तरम् अपि न चोपति? कस्य हृदयं नास्ति? किं वेगेन वर्धते इति। युधिष्ठिरः वदति, मत्स्यः निद्रायामपि नेत्रं न निमिषति। अण्डं जन्मनः अनन्तरम् अपि न चोपति। शिलायाः हृदयं नास्ति। नदी वेगेन वर्धते इति। मध्ये कदाचित् यक्षः प्रश्नस्य अन्ते वदति, उत्तरम् उक्त्वा जलं पिब नय च इति। उत्तरम् उक्त्वा युधिष्ठिरः वदति, हे यक्ष, मम उत्तराणां विषये भवान् किं चिन्तयति इति अहं न जानामि इति। तदा यक्षः उत्तरं न वदति। अग्रे अपि प्रश्नान् पृच्छति। मध्ये कस्यचित् उत्तरस्य अनन्तरं यक्षः वदति, हे युधिष्ठिर, त्वं सम्यक् उत्तराणि वदसि इति। पुनः कतिचन प्रश्नान् पृच्छति। अग्रे यक्षः वदति, कः पुरुषः इत्यस्य प्रश्नस्य उत्तरं सम्यक्, तथा एव सर्वधनी नरः कः इत्यस्य अपि। अतः तव अनुजेषु एकः जीवनं पुनः प्राप्नोतु। सः कः इति
तव इच्छा वद इति। युधिष्ठिरः वदति, यः श्यामवर्णः अस्ति, यस्य नेत्रे रक्तवर्णे बृहत् शालवृक्षः इव उन्नतः, सः विस्तृतम् उरः तस्य। हे यक्ष, एषः नकुलः महाबाहुः जीवतु इति। यक्षः वदति, हे राजन्, एतत् कथं? भीमः तव प्रियतमः इति श्रूयते। भीमः शक्तिशाली अस्ति, अर्जुनः पराक्रमशीलः। एतौ कुन्तीपुत्रौ त्यक्त्वा माद्र्याः पुत्रः नकुलः जीवतु इति किमर्थं वदसि इति। युधिष्ठिरः वदति, यः धर्मं हन्ति सः एव हतः भवति। यः धर्मं रक्षति तं धर्मः रक्षति। अतः अहं धर्मं न त्यजामि। हे यक्ष, नकुलः जीवतु। युधिष्ठिरः कदापि धर्मस्य त्यागं न करोति इति मानवाः जानन्तु। मम जनकस्य द्वे भार्ये स्तः, एका कुन्ती, अन्या माद्री। मम मनसि यथा कुन्ती तथा एव माद्री। अहम् एकः कौन्तेयः जीवितः अस्मि, तथा एव एकः माद्रेयः अपि जीवितः भवतु। अतः हे यक्ष, नकुलः जीवतु इति। यक्षः वदति, हे भरतर्षभ, अर्थस्य च कामस्य च अपेक्षया त्वम् आनृशंस्यम् इच्छसि। अतः तव अनुजाः सर्वे अपि जीवन्तु इति। ततः सन्तुष्टः यक्षः निजरूपं धरति। अहं यमधर्मराजः, युष्माकं परीक्षां कृतवान्, विजयः भूयात् इति सः वदति। पाण्डवाः तं नमस्कुर्वन्ति। यमः अदृश्यः भवति। भ्रातरः जलं पीत्वा स्वकुटीरं प्रतिगच्छन्ति इति शम्। आनृशंस्यम् इत्युक्ते अहिंसा।